काथ्यै देवी स्तोत्र नमस्ते त्रिजगद्वन्दे सङ्ग्रामे जयदायिनी विजयं देहि कात्यायनि नमोस्तु ते सर्वषष्टिमये दुष्टरिपुनिग्रहकारिणि दुष्टरुम्बिनी सङ्ग्रामे जयं देहि नमस्तु ते त्वमेका परमाशक्ति सर्वभूतेष्वस्थिता संग्रामे। जयं देहि नमस्तु ते रणप्रिये रक्तभक्षे मासभक्षणकारिणि प्रपन्नार्ति हरे युद्धे जयं देहि ते खट्वाङ्गशिखरे मुण्डमालाद्योतितविग्रहे ये त्वां स्मरन्ति दुर्गेषु तेषां दुःखरा भव त्वत्पादपङ्कजातैनं नमस्ते शरणप्रिये विनयशायरणेशत्रुन् जयन्ते जयन्देहि नमस्तु ते अचिन्त्य विक्रमे चिन्त्य रूपसौन्दर्यशालिनी अचिन्त्य चरिते चिन्त्य जयं देहि नमोस्तु ते ये त्वं स्मरन्ति दुर्गेषु देवीं दुर्गविनाशिनि नावसिदन्ति दुर्गेषु जयं देहि नमोस्तु ते महिषासृप्ते सङ्ख्ये महिषासुरमर्दिनि शरण्ये गिरिकन्ये मे जयं देहि नमोस्तु ते दे। प्रसन्नावदने चण्डी चण्डासुरविमर्दिनि सङ्ग्रामे विजयं देहि शत्रुञ्जयि नमोस्तु ते रक्ताक्षी रक्तदशने रक्तचर्चितगात्रके रक्तबीजनिहन्त्री त्वं जयं देहि नमोस्तु ते निशुम्ब शुम्बसंहद्रि विश्वकर्त्री सुरेश्वरी शत्रुन् रणे नित्यं जयं देहि नमस्तु ते भवन्ये सर्वमेव त्वं पालयसि सर्वदा रक्षविश्वमिदं मातृहत्वेतां दुष्टराक्षसान् त्वं हि सर्वगता शक्तिर्दुष्टमर्दनकारिणी प्रसीर जगतामा तद् जयं देहि नमोस्तु ते परिपालिनी सद्वृत्तपरिपालिनि निपातय रणेशत्रून् जयं देहि नमोस्तु ते